रागाः विषयः यस्य तत् वीतरागविषयं चित्तम्। अर्थात यदा मनः विरक्तं कमपि महापुरुषं भावयति, मनः तत्र एकाग्रं भवति, तर्हि ततः अपि अस्माकं मनः एकाग्रं भवति। अर्थात वीतरागिणः सन्ति, यथा शुकब्रह्मर्षिः, व्यासमहर्षिः, वाल्मीकिमहर्षिः, शङ्कराचार्याः, रामकृष्णपरमहंसाः, अरविन्दमहर्षयः, रमणमहर्षयः, एवं बहवः, ज्ञानदेवमहाराजाः, एते सर्वेपि वीतरागाः। अर्थात तेषां मनसः रागः गतः, वीतरागाः ते। अर्थात वस्तुतः समभावेन वर्तमानाः ते सर्वेपि महात्मानः। तेषु यदि मनः गच्छति, अर्थात तद्विषयकं चिन्तनं यदि मनः करोति, तर्हि मनः एकाग्रं भवति। वीतरागविषयं वा चित्तं। यदि साधकस्य मनः तं महर्षिं, तस्य महर्षेः मानसिकीं स्थितिं यदि चिन्तयेत्, यदि भावयेत्, तर्हि तस्यापि मनः एकाग्रं भवति। उदाहरणार्थं वयं रमणमहर्षेः जीवनं पश्यामः। सः 17 वर्षीयः विरक्तो भूत्वा स्वगृहं सर्वं त्यक्त्वा कौपीनधारी भूत्वा अरुणाचलं गतवान्। 17 वर्षीयः अरुणाचलपर्वतम् अधिरुह्य तत्र निर्याणपर्यन्तम् अवसत्। अतः रमणमहर्षेः जीवने वयं पश्यामः, सः पूर्णरूपेण विरक्तः, वीतरागः नाम तादृशः। सः कौपीनं त्यक्त्वा अन्यत् किमपि नाभिलषितवान्, अन्यत् किमपि प्राप्तुं प्रयत्नं न कृतवान्, अन्यत् किमपि तस्य मनसि नासीत्। तथा वयं भागवते पश्यामः शुकब्रह्मर्षेः विषये, यत् सः जन्मनैव विरक्तः इति। अतः सः जातः यदा गृहादिकं परित्यज्य गच्छन् आसीत्, तदा तं प्रव्रजन्तमनुपेतमुपेतकृत्यं द्वैपायनो विरहकातर आजुहाव हा पुत्रपुत्रेति तं तरवोभिनेधु इति भागवते श्रूयते। अर्थात सः यदा शुकमहर्षिः धावन् आसीत्, गृहात् दूरं गच्छन् आसीत्, तदा विरहकातरः व्यासमहर्षिः हा पुत्र इति निनादं कृतवान् इति। तर्हि वस्तुतः शुकमहर्षेः तादृशी स्थितिः। स्कन्दपुराणेपि तस्य प्रसङ्गः लभ्यते, यदा शुकमहर्षिः व्यासमहर्षिम् उपसृत्य पृच्छति, जनक, अहं ब्रह्मविद्यां प्राप्तुम् इच्छामि इति। तर्हि व्यासमहर्षिर्वदति, हाँ, तद्विषये यावद् वक्तव्यं मया उक्तं, यावत् पाठनीयं मया पाठितम्, इदानीं यावत् बोद्धव्यं भवति तावत् बुद्धं। तथापि यदि ते मनसि शङ्का भवेत्, तर्हि जनकमहाराजं प्रति गच्छ इति। तर्हि शुकमहर्षिः जनकस्य सभां गच्छति। तत्र जनकः शुकमहर्षेः आगमनं ज्ञात्वा वदति, इदानीं कतिपयदिनानि यावत् सः अत्रैव भवतु, अनन्तरम् अहं दर्शनं दास्यामि इति। तर्हि एकसप्ताहं यावत् शुकमहर्षिः एकत्र उपविशति। तस्य विनोदार्थं तत्र नर्तक्यः आगच्छन्ति, सर्वविधविनोद उपायाः तत्रैव आगच्छन्ति। तथापि शुकमहर्षिः तत्रैव निर्विकारः सन् उपविष्टो भवति। तदनन्तरं जनकमहाराजः आगत्य तं पृच्छति, कीदृशम् अनुभवं भवान् प्राप्तवान्, कीदृशं सौख्यमत्र अनुभूतवान्। तर्हि शुकमहर्षिः वदति, एतत् सर्वं यदत्र प्रस्तुतं तत्र मम मनः न लग्नमासीत्, मम मनसि तस्य कोऽपि विकारो नाभवत् इति। तच्छ्रुत्वा जनकमहाराजः कथयति, एषा ब्राह्मी स्थितिः। वस्तुतः यत् शास्त्रेषु उपदिष्टं तत् भवान् पूर्वमेव अधिगतवान्, भवान् तत्स्वरूपः ब्रह्मस्वरूपः, इतोपि अग्रे किमपि बोद्धव्यं नास्ति, उपदेष्टव्यं नास्ति इति। अतः वयम् एतेभ्यः पुराणप्रसङ्गेभ्यः जानीमः यत् शुकमहर्षिः, रमणमहर्षिः, अरविन्दयोगी, रामकृष्णपरमहंसः
इत्यादयः प्राचीनकाले आसन्, मध्यकालीने जाताः, वर्तमानकालेपि सन्ति, तथा अग्रेपि भविष्यन्ति। एते सर्वेपि विरक्ताः सन्तः जगदिदम् उद्धारयन्ति। अतः तेषु यदि अस्माकं मनः गच्छेत् तर्हि अस्माकं मनः विरक्तं भूत्वा तादृशं भूत्वा स्थिरं भवेत् इति अत्र सूच्यते सूत्रेण, वीतरागविषयं वा चित्तम् इति। पुनः केवलम् अयमेव उपायो नास्ति, स्वप्ननिद्रा ज्ञानावलम्बनं वा, स्वप्ननिद्रा ज्ञानावलम्बनं वा इति सूत्रं। तर्हि अत्र कथम् अन्वयः? स्वप्ननिद्रा ज्ञानावलम्बनं वा मनः पुनः स्थितिहेतुर्भवति इति। यदि मनः स्वप्नज्ञानं वा निद्राज्ञानं वा अवलम्बते तर्हि तस्मिन् क्षणे तत् एकाग्रं स्थिरं भवति। कथं? स्वप्नज्ञानं, स्वप्ने यः कश्चन अभीष्टं प्रियं वस्तु जनं वा पश्यति, तदनन्तरं जागरितो भूत्वा सः तत्रैव मनः निदध्यात् तर्हि तत्र मनः एकाग्रं भवति इति अस्माकं साधारणः अनुभवः। वयं कञ्चन प्रियं जनं स्वप्ने दृष्ट्वा उत्थाय च तत्रैव किञ्चित् कालं यावत् वयं मनः स्थापयामः तर्हि अस्माकं मनः एकाग्रं भवति, अन्यत् किमपि न चिन्तयति। तथा स्वप्नज्ञानम् इति एतस्य नाम। यथा कश्चन भक्तः भगवतः दर्शनं प्राप्तवान् स्वप्ने, ततः उत्थाय पुनः ततः बहिरागन्तुम् अनिच्छया सः पुनः तत् स्मर्तुं प्रयत्नं कुर्यात्। यदि तेन प्रयत्नेन पुनः स्वप्नदर्शनं भवति तर्हि तस्य मनः आनन्दितं भवति, एकाग्रं भवति, स्थिरं भवति। एवमेव निद्राज्ञानम् इति ज्ञानशब्दस्य उभयत्रापि अन्वयः। निद्राज्ञानं, निद्राज्ञानं कीदृशम्? अस्माकं मनसि यस्य गुणस्य आधिक्यं भवेत् तादृशी निद्रा भवति। यदि सत्वगुणः किञ्चित् अधिकः तर्हि सा निद्रा कीदृशी भवति? सात्विकी निद्रा। पुनः राजसी निद्रा, रजोगुणः अधिकः भवति चेत्। यदि तमोगुणः अधिकः, तामसी निद्रा। तस्याः निद्रायाः तादृशः प्रभावः भवति। यथा वयं वदामः सात्विकी निद्रा जाता, कथं ज्ञातुं शक्यते? लघूनि मे गात्राणि, प्रसन्नं मे मनः, अहं सुखम् अस्वाप्सम्, अहं सुखं निद्रितः, मम सुखनिद्रा जाता इति। तथा यदि रजोगुणः अधिकः तर्हि किं करणीयं? तादृशः अनुभवः कथं भवति? तर्हि वदति रजोगुणः अधिकः भवति चेत् अरे इदानीं मम मनः मुषितमिव, इदानीं मम मनः सर्वत्र धावति, विश्रान्तिम् अप्राप्तवत् इव मम मनः धावति इति। अत्र मनः सर्वत्र धावति इति रजोगुणस्य प्रभावः। पुनः गुरूणि अवयवानि भवन्ति। तथा तमोगुणस्य आधिक्यवशात् या निद्रा जायते तत्र कथं भवति? अहं गाढम् अस्वाप्सं, न किञ्चिदवेदिशं, गुरूणि मे गात्राणि, मुषितमिव मे मनः इत्यादि अनुभवः यदा भवति तस्माद् अनुभवात् वयम् अनुमातुं शक्नुमः, अनुमानं कर्तुं शक्नुमः यत् कीदृशी निद्रा अस्माभिः प्राप्ता इति। अतः निद्रायाः अनुभवस्य अनुमानं वयं जागृत अवस्थायां कुर्मः। एवं निद्राज्ञानम् अपि अस्माकं मनसः स्थितिकारणं भवति इति। स्वप्ननिद्राज्ञानावलम्बनं वा, स्वप्नज्ञान अवलम्बनं वा, निद्राज्ञान अवलम्बनं वा मनः एकाग्रं भवति इति अस्य सूत्रस्य अर्थः। पुनः केवलम् एतावन्तः एव उपायाः भवन्ति इत्यपि न। यथाभिमतध्यानाद्वा इति एकं सूत्रं। यथाभिमतध्यानाद्वा, यथाभिमतध्यानात् अर्थात् यथा यत् यादृशम् अभिमतं तस्य तथा तादृशध्यानेन मनः एकाग्रं भवति, स्थिरं भवति। अर्थात् वस्तुतः एते उपायाः कथिताः, परन्तु एते एव भवन्ति इत्यपि निर्बन्धो नास्ति। इतोपि उपायाः भवितुम् अर्हन्ति। ते के? अनेन सूत्रेण तत्र सर्वेषां समावेशः क्रियते यत् यथा अभिमतध्यानं यदि साधकः कुर्यात्,
अर्थात मनः यत्र अधिकं गत्वा स्थिरं भवति तादृशस्य यस्य यस्य वस्तुनः यादृशं ध्यानं क्रियते तस्मात् ध्यानात् मनः एकाग्रं भवति इति। यथा पुराणेषु कथितं तर्हि अस्माकं शरीरे सर्वतीर्थानां स्थानानि द्रष्टुं शक्यानि, सर्वदेवानां स्थानानि अस्माकं शरीरे सन्ति, सर्वनदीनां स्थानानि अस्माकं शरीरे सन्ति। अतः अनया भावनया यदि शरीरे सर्वतीर्थानां, सर्वक्षेत्राणां, सर्वनदीनां, सर्वदेवानां यदि भावना क्रियते तेन मनः एकाग्रं भवति। अन्यथा सम्पूर्णं विश्वं विराट भावनया व्याप्य आत्मा तिष्ठति इति यदि चिन्तयेत् तर्हि तस्याः भावनायाः दार्ढ्येन मनः एकाग्रं भवति इति एवं यथाभिमत ध्यानाद्वा इति सूत्रेण कथितम्। एवं ध्यानं क्रियते चेत् अभ्यासेन वैराग्येण च मनः एकाग्रं भूत्वा कियत्पर्यन्तं ज्ञानं प्राप्तुं शक्नुयात्। इदानीम् एकेन सूत्रेण एतत् कथ्यते। परमाणु परममहत्वान्तो अस्य वशीकारः, परमाणु परममहत्वान्तो अस्य वशीकारः इति। अस्य साधकस्य योगिनः वशीकारः कियत्पर्यन्तं भवति? परमाणुपर्यन्तं, परममहत्पर्यन्तं। वस्तुतः वयं सर्वस्यापि विश्वस्य विश्लेषणं कुर्मः तर्हि वस्तुतः सूक्ष्मतमं किं तथा महत्तमं किम् इति पश्यामः चेत् तत्र ज्ञायते परमाणुः इति सूक्ष्मतमः पदार्थः, परममहत् इति परममहत् पदार्थः। तत्र योगिनः मनः यदि सूक्ष्मविषये स्थाप्यते चेत् परमाणुपर्यन्तमपि गन्तुं शक्नोति। यदि महति पदार्थे स्थाप्यते चेत् तन्मनः परममहत्तत्वपर्यन्तमपि प्रवेष्टुं शक्नोति। एवं योगिनः योगबलस्य कारणेन मनः एतादृशं भवति यत् परमाणुपर्यन्तं गत्वा तत्र रहस्यं ज्ञातुं शक्नोति, तथा परममहत्पर्यन्तं व्याप्तं यत् तत्त्वं वर्तते महत्तत्त्वं तावत्पर्यन्तमपि गत्वा तस्यापि रहस्यं ज्ञातुं शक्नोति। तादृशं सामर्थ्यं योगाभ्यासबलेन सम्पाद्यते इति अत्र अनेन सूत्रेण कथितं। पुनः पूर्वं यत् सम्प्रज्ञातः असम्प्रज्ञातः इति समाधिप्रकारद्वयं यत् कथितं तस्य इदानीं पुनः स्वरूपं स्पष्टीकर्तुम् इदं सूत्रं प्रवर्तते। क्षीणवृत्तेरभिजातस्येव मणेः ग्रहीतृग्रहणग्राह्येषु तत्स्थ तत् अंजनता समापत्तिः इति। क्षीणवृत्तेरभिजातस्येव मणेः ग्रहीतृग्रहणग्राह्येषु तत्स्थ तदंजनता समापत्तिः इति। वस्तुतः समापत्तिः नाम ज्ञानं, सम्बन्धः इति अर्थद्वयमपि भवति। अत्र समापत्तिः ज्ञानं। कीदृशं ज्ञानं? क्षीणवृत्तेः, क्षीणाः वृत्तयः यस्य सः क्षीणवृत्तिः योगी, तस्य क्षीणवृत्तेः किं भवति? ग्रहीतृग्रहणग्राह्येषु, ग्रहीतृग्रहणग्राह्येषु अर्थात् ग्रहीतरि ग्रहणे ग्राह्ये च इति। ग्रहीतृग्रहणग्राह्येषु किं भवति तस्य योगिनः? तत्स्थ तदंजनता इति समापत्तिर्भवति। कथम्? अभिजातस्य मणेः इव, अभिजातस्येव मणेः। अभिजातः मणिः नाम स्फटिकमणिः। यथा स्फटिकस्य पार्श्वे वयं यत्किमपि रक्तवर्णं पुष्पं स्थापयामः तर्हि स्फटिके तस्य पुष्पस्य प्रतिबिम्बनं भवति। तत्र यदि रक्तपुष्पं स्फटिकः रक्तः भवति, यदि तत् भिन्नवर्णं तर्हि तस्य प्रतिफलनं तादृशं भवति। वस्तुतः स्फटिकमणिः तादृशः न भवति, केवलं तं वर्णं दर्शयति। तथा अत्रापि चैतन्यं
यत् शुद्धचैतन्यं स्वच्छचैतन्यं वर्तते तत् स्फटिकवत् निर्मलं, तस्य पार्श्वे चित्तवृत्तिः बुद्धिवृत्तिः इति भवति। तत् रक्तपुष्पम् अन्यवर्णपुष्पम् इव। तर्हि यादृशं पुष्पं स्फटिकस्य पार्श्वे भवति, स्फटिकं तादृशम् इव आत्मानं दर्शयति, परन्तु तादृशं न भवति। तथा अत्रापि आत्मा पुरुषः जीवः अथवा चैतन्यं बुद्धिवृत्तिः यादृशी भवति तादृशवृत्तेः समानरूपतां दर्शयति, परन्तु न भवति। वस्तुतः इदमेव रहस्यं। दुःखं वा भवतु, सुखं वा भवतु, मोहो भवतु, रागो वा भवतु, एतत् सर्वं मनसः अथवा बुद्धिवृत्तेः। परन्तु चैतन्यरूपी पुरुषः केवलम् अविद्यया तत्र आत्मारोपं कृत्वा अहमेव सुखी दुःखी इत्यादि भावनाः प्राप्नोति इति दर्शनं कथयति। तर्हि क्षीणवृत्तेः यस्य ताः वृत्तयः मनसः क्षीणाः सः अभिजातस्यैव मणेः स्फटिकमणिरिव भवति। तेन कारणेन ग्रहीतृग्रहणग्राह्येषु तस्य तत्स्थ तदञ्जनता इति समापत्तिर्भवति। ग्रहीतृ इति पुरुषस्य, ग्रहीता आत्मा। अतः ग्रहीतरि आत्मनि ग्रहणं नाम ज्ञानं, ज्ञाने ग्राह्यं नाम बाह्यवस्तु किं वा पदार्थः, तस्मिन् ग्रहीतृ ग्रहण ग्राह्य इति त्रये तृतयेपि तस्य किं भवति, क्वचित् ग्राह्ये तत्स्थ अर्थात् तत्र स्थितिर्भवति, तदञ्जनता अर्थात् तदुपरागः भवति। क्वचित् ग्रहणे अर्थात् ग्रहणप्रक्रियायां व्यापारे ज्ञाने तत्स्थ तदञ्जनता समापत्तिर्भवति साधकस्य। अर्थात् तादात्म्यं क्वचित् पदार्थेन सह भवति, क्वचित् ग्रहणेन सह भवति, क्वचित् ग्रहीत्रा पुरुषेण सह भवति। अतः यत्र ग्रहीता स्वयं पुरुषः तत्र वस्तुतः ज्ञेयपदार्थः अपरः नास्ति। विज्ञातारम् अरे केन वा विजानीयात् इति उपनिषन्मन्त्रः खलु। अतः अत्र सः वस्तुतः आत्मानं विषयत्वेन जानाति इति भावयति, परन्तु वस्तुतः ज्ञाता स्वयमिति कारणेन सः न जानाति इति। क्षीणवृत्तेः अभिजातस्यैव मणेः ग्रहीतृग्रहणग्राह्येषु तत्स्थ तदञ्जनता समापत्तिर्भवति इति अनेन सूत्रेण प्रतिपाद्यते। इदं सूत्रं सम्प्रज्ञातसमाधेः स्वरूपं कथयति इति केचन व्याख्यातारः कथयन्ति, केचन अत्रैव लययोगं पश्यन्ति। वस्तुतः पुराणेषु अन्यत्र च 15 प्रकाराः योगाः प्रामुख्येन प्रदर्शिताः। अत्र सूत्रेषु त एव योगाः नाम्ना यद्यपि नोल्लिखिताः तथापि सूचिताः इति नारायणतीर्थनामकैः महद्भिः पंडितैः सन्यासिभिः एतत् कथितं यत् 15 योगप्रकाराः ये लोके प्रसृताः प्रचारे सन्ति ते सर्वेपि योगाः अत्र योगदर्शने अस्माभिः द्रष्टुं शक्याः। अतः यः कश्चन योगः बहिर्दृश्यते सः पतञ्जलिना पूर्वं न प्रोक्तः इति अस्माभिः आक्षेपः न करणीयः। सः यत्र कुत्रापि येन केनापि सूत्रेण अत्रैव कथितः इति अस्माभिः ज्ञेयं भवति। यथा अस्मिन् सूत्रे लययोग इति शब्दः यद्यपि न प्रदत्तः तथापि लययोगस्य इदमेव लक्षणं तत्स्थ तदञ्जनता इति। अतः मनः तेन तेन सह तादात्म्यं प्राप्य तत्र लीयते इति अनेन सूच्यते। इदानीम् अत्र पुनः प्रकाराः समापत्तेः दर्श्यन्ते। यथा सवितर्का निर्वितर्का सविचारा निर्विचारा इति वस्तुतः ये प्रकाराः पूर्वं कथिताः ते प्रकाराः अत्र पुनः सूक्ष्मया रीत्या प्रदर्श्यन्ते। ते के प्रकाराः? सवितर्क समापत्तिः इति एकः प्रकारः, निर्वितर्क समापत्तिः इति अपरः प्रकारः, सविचार समापत्तिः निर्विचार समापत्तिः इति समापत्तीनाम् एते 4 प्रकाराः। तत्र सवितर्का का भवति? तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः। सवितर्का समापत्तिः इति लक्ष्यं। तस्य लक्षणं शब्दार्थज्ञानविकल्पैः
संकीर्णा इति। शब्दविकल्पैः अर्थविकल्पैः ज्ञानविकल्पैः संकीर्णा। संकीर्णा नाम व्यामिश्रिता इत्यर्थः। तर्हि यस्यां समापत्तौ एते विकल्पाः व्यामिश्रेण रूपेण भवन्ति सा समापत्तिः सवितर्का समापत्तिः। पश्यामः वयं शब्दस्य विकल्पाः भवन्ति। वस्तुतः गौः इति वयं वदामः, पुस्तकम् इति वयं वदामः। तर्हि तत्र पुस्तकम् इति भिन्नभिन्नवर्णाः सन्ति, शब्दधर्माः सन्ति। यथा तार, मध्य, मन्द्र इति शब्दधर्माः, उदात्त, अनुदात्त, स्वरित इति शब्दधर्माः। ते शब्दस्य एवं अर्थस्य केचन धर्माः भवन्ति। पुस्तकं सुन्दरं भवति, लघुपुस्तकं भवति, बृहत् पुस्तकं भवति, वर्णयुक्तं पुस्तकं भवति, अस्य विषयस्य पुस्तकं भवति इत्यादि सर्वेपि धर्माः विषयगताः धर्माः। अतः शब्दस्य धर्माः भिन्नाः, अर्थस्य धर्माः भिन्नाः, तथा तस्य पदार्थस्य ज्ञानस्यापि धर्माः भिन्नाः। यतः एतत् ज्ञानं रूपरहितम् अन्तर्वर्तमानं, पदार्थस्तु साकारः, ज्ञानं निराकारं। तथापि सः पदार्थः तस्मै ज्ञानाय स्वं रूपं ददाति वा इति भाति। अतः वस्तुतः इदानीम् अस्माभिरेवं ज्ञातव्यं यथार्थरूपेण यत् शब्दगताः धर्माः भिन्नाः, पदार्थगताः धर्माः भिन्नाः, ज्ञानस्य धर्माः भिन्नाः इति। परन्तु एतत् सर्वमपि पृथग्रूपेण न गृहीतं, व्यामिश्रितमेव भवति। तर्हि तत्र स्थूलपदार्थे यदा मनः निधीयते तदा या समापत्तिर्जायते सा समापत्तिः सवितर्का समापत्तिः। स्थूलं विषयम् अवलम्ब्य उत्पन्ना एका स्थितिः, परन्तु तत्रापि शब्दार्थज्ञान विकल्पाः सर्वेपि सम्मिश्रिताः इति। स्मृतिपरिशुद्धौ स्वरूपशून्यमिव अर्थमात्र निर्भासा निर्वितर्का। स्मृतिपरिशुद्धौ स्वरूपशून्यमिव अर्थमात्र निर्भासा निर्वितर्का इत्युच्यते। इदानीं निर्वितर्का समापत्तिः कीदृशी इति अनेन सूत्रेण बोध्यते। एतत् सूत्रम् एतत् प्रतिपादयति यत् स्मृतिपरिशुद्धौ अर्थात् सर्वविधा स्मृतिः यदि मनसः गता, स्मृतेः परिशुद्धिः मनसि जाता, तदा स्वरूपशून्यमिव तस्याः समापत्तेः स्वरूपं न भवति, मनसः स्वरूपं न भवति इव जायते। यद्यपि मनः भवति तदापि तस्य स्वरूपं नास्ति इव भाति। तादृशी एका स्थितिर्भवति। अर्थमात्र निर्भासा, पदार्थस्यैव निर्भासः अर्थात् भानं तस्मिन् भवति। एवं स्वरूपं नास्ति इव तत्र भवति, अर्थमात्रस्यैव पदार्थमात्रस्यैव भानं भवति, स्मृतिः मनसः व्यापकता भवति, सा एका समापत्तिः। तस्याः नाम निर्वितर्का इति। निर्वितर्का समापत्तिः इति तस्याः नाम। एतद्द्वयमपि समापत्ति प्रकारद्वयमपि स्थूलविषयकम्, अर्थात् अत्र स्थूलः विषयः भवति। इदानीम् एताभ्यामेव अस्माभिः सविचारा निर्विचारा इति समापत्तिप्रकारद्वयं ज्ञातव्यं भवति। अत एव इदानीम् एतेन सूत्रेण कथ्यते एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता। एतया एव अर्थात् एतया सवितर्क निर्वितर्क समापत्त्या सविचारा निर्विचारा च सूक्ष्मविषया समापत्तिः कथिता व्याख्याता इति। अर्थात् यथा अत्र सवितर्कायां वा निर्वितर्कायां स्थूलः विषयः भवति, तावत् सवितर्कसमापत्तौ व्यामिश्रितं भवति, निर्वितर्कसमापत्तौ न भवति। तथैव सूक्ष्मविषयः सविचारसमापत्तौ व्यामिश्रितः भवति, निर्विचारसमापत्तौ पृथक् भवति। एतेन एतया सवितर्कनिर्वितर्कसमापत्त्या सविचारनिर्विचारसमापत्तिरपि व्याख्याता। केवलम् इयान् भेदः यत् वितर्कसमापत्तौ तावत् स्थूलः विषयः, विचारसमापत्तौ सूक्ष्मः विषयः।
पूर्वमपि अस्माभिः तत्र दृष्टम् आसीत् यत् मनः आदौ स्थूलं विषयम् अवलम्ब्य प्रवर्तते, स्थूलात् विषयात् सूक्ष्मं प्रति गच्छति। यदा स्थूले दोषान् पश्यति तदा मनः ततः विरक्तं भूत्वा पुनः अग्रे सूक्ष्मं प्रति गच्छति, ततोपि सूक्ष्मतरं प्रति गच्छति, ततोपि सूक्ष्मतमं प्रति गच्छति। अनया रीत्या मनः अन्तिमं तत्त्वं प्रत्यपि गन्तुं शक्नोति। तावत् गत्वा ततः मनः विलीनं भवति इति एतद् रहस्यम्। अतः वदति सवितर्कसमापत्तिः, ततोपि सूक्ष्मं निर्वितर्कसमापत्तिः, ततोपि सूक्ष्मं सविचारसमापत्तिः, ततोपि सूक्ष्मम् इति निर्विचारसमापत्तिः इति सूत्रद्वयेन अत्र कथितम्। अस्तु, तर्हि सूक्ष्मविषयं प्रति गच्छति मनः इत्युच्यते चेत् कियत्पर्यन्तं? किं तत् अन्तिमं सूक्ष्मतत्त्वम् अत्र योगदर्शने प्रतिपिपादयिषितम् इत्युक्ते वदति सूक्ष्मविषयत्वं च आलिङ्गपर्यवसानम् इति। सूक्ष्मविषयत्वं च अर्थात् मनः सूक्ष्मविषयपर्यन्तं गच्छति इत्युक्ते कियत्पर्यन्तम्? आलिङ्गपर्यवसानम्। तत्र अलिङ्गपर्यवसानम् इति छेदः करणीयः। अलिङ्गपर्यवसानम् इत्यत्र तावत् पर्यन्तमिति। कियत्पर्यन्तम्? अलिङ्गपर्यन्तम्। अलिङ्गं किं भवति? अलिङ्ग नाम प्रकृतिः, अलिङ्गं नाम प्रधानं। वस्तुतः सर्वस्याः अपि सृष्टेः मूलकारणं या प्रकृतिर्भवति तस्याः अपि कारणं नास्ति, तदेव अन्तिमं कारणम् इति सांख्यदर्शने भाव्यते, प्रतिपाद्यते। अतः तत् प्रकृतितत्त्वम् अलिङ्गम् अर्थात् स्वयं लिङ्गरहितं, कारणरहितम्। अर्थात् प्रकृतिरपि कुतश्चित् अन्यस्मात् भवति, अन्यस्मात् सृज्यते इति नास्ति। अतः तदेव अन्तिमं, तत् अलिङ्गम् अर्थात् तदुपरि लिङ्गं कारणं नास्ति। पुनः तस्य अधः महत् इति भवति। महत्तत्त्वम् उभयविधं। तद् वस्तुतः प्रकृतेः निष्पन्नं महत्तत्त्वं, पुनः तद् महत्तत्त्वम् अहङ्कारं जनयति। अतः तद् उभयविधम्। अहङ्कारोऽपि महत्तत्वात् उत्पन्नं तत्त्वं, पुनः तद् अहङ्कारतत्त्वम् इन्द्रियाणि भूतानि च तन्मात्राणि च निष्पादयति। तेन कारणे तदपि उभयविधं। परन्तु अग्रे गत्वा यदा वयम् 11 इन्द्रियाणि पश्यामः, तानि इन्द्रियाणि, तानि भूतानि च पुनः अग्रे न निष्पादयन्ति। पञ्चभूतानि 11 इन्द्रियाणि इति एतानि तत्त्वानि अग्रे किमपि न सृजन्ति इति तेन कारणेन तानि वस्तुतः कस्यापि जनकानि न भवन्ति। तर्हि एवं वयम् अस्य विश्वस्य विश्लेषणं कुर्मः तर्हि वयं पश्यामः स्थूलरूपेण पञ्चभूतानि दृश्यन्ते, 11 इन्द्रियाणि, भूतेन्द्रियात्मकं दृश्यं भवति। एतस्य कारणम् अन्विष्यामः तर्हि स्थूलस्य कारणं सूक्ष्मं, तर्हि एकैकस्य भूतस्य कारणम् एकैकं तन्मात्रम्। 11 इन्द्रियाणामपि कारणम् अहङ्कारः, एतेषां तन्मात्राणामपि कारणम् अहङ्कारः। पुनः अहङ्कारस्यापि कारणं किं भवति इति वयम् अन्विष्यामः तर्हि तत्र अहङ्कारस्य कारणं महत्तत्वं, बुद्धितत्वं। बुद्धितत्वस्यापि कारणं किमिति यदि अन्विष्यते तर्हि तत्र प्रकृतितत्वं। परन्तु प्रकृतितत्वं केवलं सृष्टेः कारणं न भवति यावत्पर्यन्तं तस्य चैतन्यस्य संयोगो न भवति। अतः प्रकृति पुरुष संयोगः तत्कृतः सर्गः। प्रकृतितत्वम् इति अलिङ्गतत्वम् अर्थात् यस्य पुनः कारणं नास्ति तादृशं तत्त्वं, तत्तत्त्वं यदि पुरुषतत्त्वेन सह संयोगं प्राप्नोति, सन्निधिं प्राप्नोति तर्हि इयं विविधा सृष्टिर्भवति। योगिनः मनः सूक्ष्मतत्त्वपर्यन्तं गन्तुं समर्थं भवति। तत् सूक्ष्मतत्त्वम् अन्तिमं नाम प्रकृतितत्त्वम् अलिङ्गं तत्त्वमिति। अलिङ्गं लिङ्गम् इति वस्तुतः अत्र कारणस्य निर्देशस्य कृते प्रयुक्तः। इदानीं पुनः अग्रे गत्वा सूक्ष्मविषयत्वं च आलिङ्गपर्यवसानम् इति कथयित्वा चतुस्सॄणाम् अपि समापत्तीनाम् एकेन शब्देन नामकरणं भवति। ताएव सबीजः समाधिः इति सूत्रं। ताएव सबीजः समाधिः
ताः एव सबीजः समाधिः। अत्र व्याख्यातॄणां मतानुसारम् एव शब्दः भिन्नक्रमः, अर्थात् ताः एव इति यद्यपि एव शब्दः ता इति शब्देन सह दृश्यते, तथापि अयं शब्दः कुत्र योजनीयः? समाधि इति शब्देन योजनीयः। तर्हि ताः अर्थात् पूर्वोक्ताः चतस्रः समापत्तयः काः? सबीज समाधिरेव, अर्थात् सबीज एव समाधिः, न तु निर्बीजः इति। अर्थात् सवितर्कसमापत्तिः, निर्वितर्कसमापत्तिः, सविचारसमापत्तिः, निर्विचारसमापत्तिः इति चतस्रः समापत्तयः, अर्थात् चतुष्प्रकाराणि ज्ञानानि कीदृशानि भवन्ति? सबीजसमाधि नामकानि भवन्ति। अत्र सबीजः अर्थात् बीजेन सहितः, बीजेन सहितः समाधिर्भवति चेत् सबीजसमाधिः। तर्हि यस्यां समाध्यवस्थायां बीजं भवति, बीजं नाम अत्र अविद्यासंस्कारः। यत्र अविद्यासंस्कारो भवति तत्र गाढः गूढश्च सः संस्कारः अग्रे स्वं विपाकं जनयेत्, स्वं फलं जनयेत्। अतः तत्र बीजमस्ति, यावत्पर्यन्तं बीजं समर्थं भवति तावत्पर्यन्तं तत्र अंकुरस्य उत्पत्तेः शक्यता भवति। एवं अविद्यायाः संस्कारस्य लेशकारणेन अग्रे गत्वा पुनः क्लेशाः उत्पद्येरन्, पुनः क्लेशानां कारणेन जन्मापि भवेत्, एवं जन्मसंस्कारचक्रमपि पुनः पुनः प्रवर्तयेत् इति वदति। अतः अत्र एवं निदर्शितं यत् एताः समापत्तयः सबीजसमाधिनाम्ना व्यवहृताः भवन्ति इति। पुनः एतासु मध्ये या अन्तिमा वर्तते निर्विचारसमापत्तिरिति, सा वस्तुतः अभ्यसनीया। किमर्थं? तस्याः पुनः पुनः अभ्यासेन किं भवति? इदानीम् एकेन सूत्रेण कथ्यते, निर्विचारवैशारद्ये अध्यात्मप्रसादः, निर्विचारवैशारद्ये अध्यात्मप्रसादः। निर्विचारस्य वैशारद्ये, निर्विचारस्य वैशारद्यं नाम निर्विचारस्थितेः विशारदता, स्पष्टता। यदि सा स्थितिः शांता शुद्धा स्वच्छा स्थिरा भवति तर्हि किं भवति? अध्यात्मप्रसादः। अध्यात्मम् इति समासः, तस्य अर्थः आत्मनि। आत्मनि किं भवति? प्रसादः, प्रसन्नता भवति। अर्थात् यदा यदा वयं योगाभ्यासं कृत्वा निर्विचारसमापत्तिपर्यन्तं गच्छामः, निर्विचारसमापत्तेः अनुभवं प्राप्नुमः, तर्हि निर्विचारसमापत्तिः स्थिरा। अर्थात् निर्विचारसमापत्तिः का कीदृशी अस्माभिः अवलोकिता? निर्विचारसमापत्तिर्नाम यत्र सूक्ष्मविषयम् अवलम्ब्य मनः एकाग्रं भवति इति। तर्हि सूक्ष्मविषयपर्यन्तं मनः गच्छति चेत् तत् प्रसन्नं भवति। अत एव तत्रापि पूर्वम् एकेन सूत्रेण कथितं तत् प्रतिषेधार्थम् एकतत्वाभ्यासः, चित्तविक्षेपनिराकरणार्थम् एकतत्वस्य अभ्यासः अस्माभिः करणीयः इति खलु तत्र कथितं। तस्यैव इदानीम् एकम् अनुवर्तनम् अत्र कृतं यत् निर्विचारस्य वैशारद्ये अध्यात्मप्रसादो भवति इति। चत्वारः तत्र प्रकाराः समापत्तेः, तेषु अन्तिमः प्रकारो नाम निर्विचारसमापत्तिप्रकारः। यदि निर्विचारां स्थितिं वयं प्राप्नुमः तर्हि अस्माकं मनः प्रसन्नं भवति। अध्यात्मप्रसादः, प्रसन्नता इति अस्माभिः प्राप्यते इति। अस्तु, एवम् अध्यात्मप्रसादः प्राप्तः चेत् अग्रे गत्वा किं फलं तस्य? अग्रे कैवल्यस्य कृते एतत् साधनं कथं भवेत् इति जिज्ञासा भवति चेत् इदानीं सूत्रं प्रवर्तते, ऋतंभरा तत्र प्रज्ञा इति। ऋतंभरा तत्र प्रज्ञा, ऋतंभरा तत्र प्रज्ञा। तत्र तस्याम् अवस्थायां प्रज्ञा, ज्ञानं कीदृशं भवति? ऋतंभरा। अन्वर्थः इयं संज्ञा अर्थम् अनुसरति। अर्थात् ऋतं भरा इत्यस्य अयमर्थः ऋतं सत्यं भरति, बिभर्ति इति। अतः यस्मिन् ज्ञाने सत्यमेव तिष्ठति,
अर्थात यत् ज्ञानं सत्स्वरूपमेव भवति तत्। अतः तादृशी प्रज्ञा जाता चेत् सः सर्वत्रापि तत्त्वं ज्ञातुं शक्नोति। अतः निर्विचारस्य अनुष्ठानस्य पराकाष्ठायां योगी एतादृशीं प्रज्ञां प्राप्नोति। सा प्रज्ञा ऋतंभरा भवति, सर्वत्र सत्यमेव गृह्णाति, सत्यस्वरूपं भवति ज्ञानं। परन्तु एषा प्रज्ञा अपरप्रज्ञाभ्यः स्वरूपा वा विरूपा वा, अर्थात प्रज्ञा जाता परन्तु एषा प्रज्ञा विलक्षणा वा समाना वा इति शंका भवति चेत् इदानीम् अनेन सूत्रेण कथ्यते ऋतंभरा प्रज्ञा तावत् श्रुतानुमानप्रज्ञाभ्याम् अन्यविषया विशेषार्थत्वात्, श्रुतानुमानप्रज्ञाभ्याम् अन्यविषया विशेषार्थत्वात् इति। एषा प्रज्ञा श्रुत अनुमान प्रज्ञाभ्याम् अन्यविषया भिन्नविषया इति। श्रुतानुमान प्रज्ञाभ्याम् इत्यत्र श्रुतप्रज्ञायाः अनुमानप्रज्ञायाः इयं प्रज्ञा भिन्ना। वस्तुतः वयं यदा किञ्चित् शृणुमः तर्हि श्रवणज्ञानं भवति, तत्र सापि एका प्रज्ञा श्रुतप्रज्ञा इति। पुनः अनुमानप्रज्ञा